याबरोबरच स्वस्ती वाचन होणार आहे. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ नवमोऽध्यायः. श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे. ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्. राजविद्या राजगुह्यं पवित्रमिदमुत्तमं. प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्. अश्रद्धधानाः पुरुषा धर्मस्यास्य परन्तप. अप्राप्यमान् निवर्तन्ते मृत्यु संसारवर्त्मनि. मया ततमिदं सर्वे जगदव्यक्तमूर्तिना. मत्स्थानि सर्वभूतानि न चाहन्तेष्वस्थितः. न च मत्स्थानि भूतानि पश्य मे योगमेश्वरम्. भूतभृन्न च भूतस्थो ममात्मा भूतभावनः. यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान्. तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय. सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां. कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्. प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः. भूतग्रामिमं कृत्स्नम् अवशं प्रकृते वशात्. मानसानि कर्माणि निबध्यन्ति धनञ्जय. उदासीनवदासीनम् असक्तं तेषु कर्मसु. मयाध्यक्षेण प्रकृतिः सूयते सचराचरन्. हेतुनानेन कौन्तेय जगद्विपरिवर्तते. अवजानन्ति मां मूढा मानुषीतनुमाश्रितं. परं भावमजानन्तो मम भूतमहेश्वरं. मोघाशामोघकर्माणो मोघज्ञानाभिचेतसः. राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः. भजन्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः. भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं. सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः. नमस्यतस्य मां भक्त्या नित्ययुक्ता उपासते. ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते. एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम्. अहं कतुरहं यज्ञः स्वदाहं हमौषधम्. मन्त्रोऽहमहमेवाज्यम् अहं अग्निरहमुतं. पिताहमस्य जगतो माता धाता पितामहः. वेद्यं पवित्र ओंकार ऋक्सामयजुरेव च. गतिभ्राता प्रभुः साक्षी निवास शरणं सुहृत्. प्रलयस्थानं निधानं बीजमव्ययं. सततं कीर्तयन्तो मां यतन्तव्रता. नमस्यतस्य मां भक्त्या नित्ययुक्ता उपासते. एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम्. अहं कुतुरहं यज्ञः स्वदाहं हमौषधम्. मुपाम्यहं वर्षन् विधानामि. अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन. त्रैविद्या माम सोमपापूतपापा. यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते. ते पुण्यमासाद्य सुरेन्द्रलोकं. गमशन्ति दिव्यान् विविधेव भोगान्. ते तं भुक्त्वा स्वर्गलोकं विशालं. क्षीणे पुण्ये मर्त्यलोकं विशन्ति. एवं त्रयी धर्ममणु प्रपन्ना गतागतं कामकामा लभन्ते. अनन्या चिन्तयन्तो मां ये जना पर्युपासते. तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्. ते अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च. गतिर्भ्राता प्रभुः साक्षी ये पन्यदेवता भक्त्या यजन्ते श्रद्धयान्विताः. तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम्. अहं हि सर्वयज्ञानां
भोक्ता च प्रभुरेव च न तु माम् अभिजानन्ति तत्त्वेनातश्च वन्ति ते यान्ति देवव्रता देवा पितृयान्ति पितुव्रता यान्ति यान्ति मध्याजिनोऽपि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपरुतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणं शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोहं सर्वभूतेषु ये न मे द्वेषोऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहं यपि चेत् सुदुराचारो भजन्ते मामनन्यभाक् साधुरेव समन्तव्यस् सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वच्छान्ति निगच्छति कौन्तेय प्रतिजानीहि न मे भक्त प्रणश्यति मां हि पार्थ व्यपाश्रित्य येऽपि स्युपापयोनयः स्त्रियो वैश्याः तथा शूद्रास् मां तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणाः पुण्या यजन्ते श्रद्धयान्विताः भक्त्या राजर्षयस्तथा अनित्यम् असुखं लोकम् मन्मना भव मद्भक्तो मध्याजीमान् नमस्कुरु मामि पा ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजगुह्ययोगो नाम नवमोऽध्यायः। हरये नमः हरये नमः हरये नमः।